नमो नमः। शिक्षा इति पुस्तकस्य एकवारं पुनस्मरणं करिष्यामि। तत्र प्रमुखः बिन्दुः नाम कर्तरि वर्तमानकालवाचक धातुसाधितविशेषणानि इत्युक्ते शत्रुप्रत्ययान्तानि कृदन्तानि तथा शानच् प्रत्ययान्तानि कृदन्तानि। प्रथमपाठे एव प्रत्ययान्त शब्दानां परिचयः कारितः अस्ति। इतः पूर्वं परिचयपुस्तके पदसंग्रहे शत्रुप्रत्ययान्त कृदन्तस्य उपयोगं कृत्वा वाक्यरचना करणीया इति पदसंग्रहे यानि वाक्यानि आसन् तस्मिन् एकं वाक्यम् एतद् अपि आसीत्। इत्युक्ते परिचयपुस्तके एव पदसंग्रहः इति विभागे सप्तमं वाक्यं शत्रुप्रत्ययान्त शब्दस्य योजनां कृत्वा एतस्य वाक्यस्य रचना करणीया इति दर्शितम् आसीत्। किन्तु कः एषः प्रत्ययः कथं योजितः भवति तस्य उपयोगः कथं करणीयः इति एतत् सर्वं शिक्षापुस्तके अस्ति। प्रथमपाठे एतस्य निर्माणं कथं भवति इति लिखितम् अस्ति। लट् लकारस्य क्रियापदानि सन्ति। पठन्ति, हसन्ति, लिखन्ति, चलन्ति इति प्रथमपुरुषे बहुवचनम् अस्ति। एतेषां रूपाणां मध्ये यदि ति निष्कासयामः तर्हि पठन्, लिखन्, चलन्, हसन्, पिबन् इति रूपं भवति। एतद् रूपं शत्रुप्रत्ययान्तं कृदन्तम् अस्ति। एतस्य उपयोगः कः? एतस्य उपयोगः वर्तमानकालं दर्शयितुं भवति। अतः एतत् वर्तमानकालवाचक कृदन्तम्। एतस्य उपयोगः कर्तरिप्रयोगे भवति, कर्तृवाच्ये भवति। अतः कर्तरि विशेषणम्। धातुतः निर्मितः शब्दः एषः, अतः एतत् धातुसाधितम्। शत्रु इति प्रत्ययस्य व्याकरणे संज्ञा अस्ति, किन्तु अत् इति केवलं योजितं भवति। पुनः शत्रुप्रत्ययः केवलं परस्मैपदीनां धातूनां कृते अस्ति। यदि धातुः परस्मैपदी अस्ति तर्हि प्रत्ययस्य योजना भवति। पुनः शत्रुप्रत्ययस्य योजनं कृत्वा एतत् कृदन्तं वयं प्राप्नुमः, तत् विशेषणम् इति रूपेण भवति। अतः तस्य उपयोगः विशेषानुसारं भवति। अत्र कर्तरिप्रयोगे कर्ता विशेष्यम्, अतः कर्तुः लिङ्गं वचनं विभक्तिः च यत्किमपि भवेत् तथा एव लिङ्गं वचनं विभक्तिः च शत्रुप्रत्ययान्तकृदन्तस्य भवति। अतः पुल्लिङ्गे छात्रः पठन्, मराठी भाषया अर्थः पुस्तक वाचणारा मुलगा, बालिका पठन्ती, पुस्तक वाचणारी मुलगी, मित्रं पठत्, पुस्तक वाचणारा मित्र, एवं रूपाणि भवन्ति। पुनः एतद् विशेषणम् अस्ति, तेन कारणेन अग्रे पुनः अन्यां क्रियाम् अपि वयं वाक्ये लेखितुं शक्नुमः। क्रियापदरूपेण लट् लकारस्य उपयोगं कृत्वा वयं वाक्यम् इतोपि वर्धयितुं शक्नुमः। छात्रः पुस्तकं पठन्
भोजनं खादति। अधुना एतद् वाक्यं मराठी भाषया अर्थः, पुस्तक वाचणारा मुलगा जेवण जेवतो. पुनः मराठीमध्ये भिन्न प्रकारेण अपि वाक्यरचना भवति. पुस्तक वाचत असताना मुलगा जेवण जेवतो. एवं असताना इति भावः वर्तमानकालवाचकः. एवं एतस्य उपयोगं कृत्वा वाक्यं वर्धयितुं शक्नुमः इति एतस्य विशेषः. अधुना एतद् विशेषणमस्ति खलु, अतः एतस्य रूपाणि कथं भवन्ति? पुल्लिङ्गे बालकः पठन्, बालकौ पठन्तौ, बालकाः पठन्तः इति प्रथमा विभक्तिः, एकवचनं, द्विवचनं, बहुवचनं च. पुनः स्त्रीलिङ्गे बालिका पठन्ति, बालिके पठन्त्यौ, बालिकाः पठन्त्यः. अनन्तरं मित्रं पठत्, मित्रे पठति, मित्राणि पठन्ति इति रूपाणि भवन्ति. द्वितीयपाठे पुल्लिङ्गशब्दानां प्रथमा एकवचनं कथं भवति इति दर्शितम् अस्ति. पुनः केचन धातवः भिन्नाः सन्ति. कथम्? एतेषां लट् लकारस्य प्रथमपुरुषस्य बहुवचनरूपाणि सन्ति. तत्र अन्ति इति प्रत्ययः नास्ति. तेषां रूपाणि कथं भवन्ति? ददाति इति एकवचनं, ददति इति बहुवचनं, दधाति इति एकवचनं, दधति इति बहुवचनं, जहाति इति एकवचनं, जहति इति बहुवचनं लट् लकारस्य. अतः तेषां शत्रुप्रत्ययान्तं रूपम् अपि भिन्नं भवति. यदा तत्र ति निष्कासयामः, अत् प्रत्ययः अस्ति, अतः ददत्, दधत्, जहत् एवं रूपाणि भवन्ति. एतानि रूपाणि पुल्लिङ्गे भवन्ति. स्त्रीलिङ्गे ददति, बालिका ददति, बालिका दधति, बालिका जहति. नपुंसकलिङ्गे पुनः मित्रं ददत्, मित्रं दधत्, मित्रं जहत् एवं रूपाणि भवन्ति. एतादृशानि कानिचन रूपाणि सन्ति. एतेषां वयं स्मरणं कुर्मः इति द्वितीयपाठे दर्शितम् अस्ति. इदानीम् एतेषां भिन्नरूपाणां प्रथमा विभक्तिः कथं भवति? बालकः बिभ्यत्, बालकौ बिभ्यतौ, बालकाः बिभ्यतः पुल्लिङ्गे, बालिका बिभ्यति, बालिके बिभ्यतौ, बिभ्यत्यौ, बालिकाः बिभ्यत्यः इति स्त्रीलिङ्गे. मित्रं बिभ्यत्, मित्रे बिभ्यति, मित्राणि बिभ्यन्ति इति नपुंसकलिङ्गे. अधुना अत्र रूपाणि कथं भवन्ति? अत् इति तकारान्तशब्दः भवति. अतः तकारान्तशब्दः यथा अस्ति, यथा मरुत् इति शब्दः अस्ति, मरुत्, मरुद्, मरुतौ, मरुतः प्रथमा, एवम् अत्र रूपाणि पुल्लिङ्गे भवन्ति. स्त्रीलिङ्गे ददति, बिभ्यति इति दीर्घ ईकारान्तशब्दः भवति. अतः नदी शब्दः अस्ति, तथा स्त्रीलिङ्गे रूपाणि भवन्ति. नपुंसकलिङ्गे पुनः जगत् शब्दः अस्ति, जगत्, जगति, जगन्ति प्रथमा, तथा रूपाणि भवन्ति इति स्मर्तव्यम्. अनन्तरं तृतीयपाठे किं दर्शितमस्ति पश्यामः. अधुना एतेषां शब्दानां
द्वितीया विभक्तिः कथं भवति तत् तृतीयपाठे दर्शितम् अस्ति। पुल्लिङ्गे बालकं पठन्तं, बालकौ पठन्तौ, बालकान् पठतः। स्त्रीलिङ्गे बालिकां पठन्तीं, बालिके पठन्त्यौ, बालिकाः पठन्तीः। नपुंसकलिङ्गे मित्रं पठत्, मित्रे पठन्ति, मित्राणि पठन्ति। अधुना एषा द्वितीया विभक्तिः अस्ति, अतः अर्थः कथं भवति? वाचणार्या मुलाला पठन्तं बालकम् अहं पश्यामि, मी पाहते। वाचणाऱ्या मुलाला मी पाहते। बालिकां पठन्तीं अहं वदामि, वाचणाऱ्या मुलीला मी सांगते, वाचणाऱ्या मुलीला मी म्हणते। मित्रं पठत अहं कथयामि, वाचणाऱ्या मित्राला मी सांगते। एवं वाक्यानि भवन्ति। इदानीमत्र द्वितीया विभक्तिः यथा विशेष्यस्य द्वितीया तथा विशेषणस्यापि द्वितीया एवं अत्र दर्शितम् अस्ति। अस्मिन् पाठे तृतीयपाठे द्वितीया विभक्तिः दर्शिता। इदानीम् अस्माकं तालिका निर्मिता भवति, पुल्लिङ्गशब्दस्य तालिका। बालकः पठन्, बालकौ पठन्तौ, बालकाः पठन्तः प्रथमा, बालकं पठन्तं, बालकौ पठन्तौ, बालकान् पठतः द्वितीया। इति अस्माकं पुल्लिङ्गशब्दस्य शत्रुप्रत्ययान्तं यत् कृदन्तमस्ति तस्य तालिकानिर्माणम् अत्र प्रारभते। यथा पुल्लिङ्गशब्दस्य तथा नपुंसकलिङ्गशब्दस्य। मित्रं पठत्, मित्रे पठन्ति, मित्राणि पठन्ति। प्रथमा मित्रं पठत्, मित्रे पठन्ति, मित्राणि पठन्ति द्वितीया। यतः नपुंसकलिङ्गशब्दस्य प्रथमा द्वितीया समाना एव दृश्यते। चतुर्थपाठे किं कथितमस्ति पश्यामः। चतुर्थपाठे पुल्लिङ्गशब्दस्य शत्रुप्रत्ययान्त पुल्लिङ्गशब्दस्य सर्वासु अपि विभक्तिषु प्रयोगः कथं भवितुमर्हति इति वाक्यरचना अस्ति खलु। वाक्यरचनायाः आधारेण दर्शितम् अस्ति। विभिन्नासु विभक्तिषु शत्रुप्रत्ययान्त पुल्लिङ्गशब्दानां रूपाणि कथं भवन्ति इति वाक्यानि तत्र सन्ति। तेषाम् उपयोगं कृत्वा वयं तालिकानिर्माणं कर्तुं शक्नुमः। तर्हि तत्र चतुर्थपाठे तालिका अपि दर्शिता अस्ति। पुल्लिङ्गशब्दस्य तालिका कथं भवति? पठन् बालकः, पठन्तौ बालकौ, पठन्तः बालकाः प्रथमा, पठन्तं बालकं, पठन्तौ बालकौ, पठतः बालकान् द्वितीया, पठता बालकेन, पठद्भ्यां बालकाभ्यां, पठद्भिः बालकैः तृतीया, पठते बालकाय, पठद्भ्यां बालकाभ्यां, पठद्भ्यः बालकेभ्यः चतुर्थी, पठतः बालकात्, पठद्भ्यां बालकाभ्यां, पठद्भ्यः बालकेभ्यः पञ्चमी, पठतः बालकस्य, पठतोः बालकयोः, पठतां बालकानां षष्ठी, पठति बालके, पठतोः बालकयोः, पठत्सु बालकेषु सप्तमी। हे पठन् बालक, हे पठन्तौ बालकौ, हे पठन्तः बालकाः संबोधनम्। एवं शत्रुप्रत्ययान्त कृदन्तस्य पुल्लिङ्गे तालिका भवति। एतेषां शब्दानाम् उपयोगं कृत्वा वयं वाक्यानि रचयामः। वाक्यरचना महत्वपूर्णा। कथं वाक्यानि भवन्ति? पठन् बालकः भोजनं खादति। अहं पठन्तं बालकम् ओदनं लड्डुकं च पृच्छामि। पठता बालकेन
लड्डुकं खादितम्। पठते बालकाय अहं श्रीखण्डं ददामि। पठतः बालकात् अहं पुस्तकं स्वीकरोमि। पठतः बालकस्य नाम श्रीरामः। पठतः बालकस्य पुस्तकं कपाटिकायाम् अस्ति। पठति बालके मम विश्वासः अस्ति। हे पठन् बालक भोजनं समापय। एवं वाक्यानि भवितुम् अर्हन्ति। इदानीं यथा पुल्लिङ्गशब्दः अस्ति तथा नपुंसकलिङ्गशब्दः अपि अस्ति। नपुंसकलिङ्गशब्दस्य अपि तालिका तत्र भवति। एषा तालिका अत्र अस्ति। पठत् मित्रं, पठन्ति मित्रे, पठन्ति मित्राणि। पठत् मित्रं, पठन्ति मित्रे, पठन्ति मित्राणि। पठता मित्रेण, पठद्भ्यां मित्राभ्यां, पठद्भिः मित्रैः। तृतीया, तृतीयातः अग्रे यथा पुल्लिङ्गशब्दस्य पुल्लिङ्गकृदन्तस्य रूपाणि भवन्ति तथा एव नपुंसकलिङ्गशब्दस्य रूपाणि भवन्ति। केवलं प्रथमा तथा द्वितीया विभक्तिः भिन्ना भवति। एतेषाम् अपि उपयोगं कृत्वा वाक्यानि रचयामः। पठत् मित्रं महाविद्यालयं गच्छति। अहं पठत् मित्रं वदामि। पठता मित्रेण मम कृते सन्देशः प्रेषितः। पठते मित्राय अहं द्विचक्रिकां ददामि। पठतः मित्रात् अहं धनं स्वीकरोमि। पठतः मित्रस्य गृहं महाविद्यालयतः दूरे अस्ति। पठति मित्रे मम स्नेहः अस्ति। हे पठत् मित्र, हे पठत् मित्र अग्रे पश्यतु। एवं रूपाणि भवन्ति। तेषां वाक्यनिर्माणं करणीयम्। इदानीम् अत्र एकः अंशः अस्ति। शिक्षा इति पुस्तके नपुंसकलिङ्गशब्दस्य रूपाणि पठत्, पठन्ति, पठन्ति प्रथमा इति लिखितम् अस्ति। यदि एषः शब्दः जगत् इति शब्दे न सदृशः भवति तर्हि जगत्, जगति, जगन्ति इति रूपाणि। तत्र द्विवचनस्य रूपं भिन्नम् अस्ति। अतः एवं द्विवचनस्य रूपं कुत्र भिन्नं भवति, केषां धातूनां भिन्नं भवति तद् अन्विष्य अत्र तालिका कृता अस्ति। एवं अत्र तालिका दर्शिता अस्ति। एषा तालिका तत्र पुस्तके नास्ति। पुस्तके केवलं प्रथमा विभक्ति रूपाणि कानि सन्ति नपुंसकलिङ्गशब्दस्य, द्वितीया विभक्ति रूपाणि कानि सन्ति इति केवलं तत्र लिखितम् अस्ति। किन्तु ये अग्रे व्याकरणे रुचिं दर्शयन्ति एतादृशः काश्चन छात्राः पूर्वम् आसन्। तैः पृष्टम्। अतः एतत् अन्वेषणं कृत्वा अत्र स्थापितम्। अस्तु, अग्रे पश्यामः। इदानीं पञ्चमपाठे किम् अस्ति? इदानीं वयं दृष्टवन्तः यत् केचन धातवः
भिन्नाः सन्ति, पुनः तेषां रूपाणि कानि सन्ति, तथा अत्र स्त्रीलिङ्गशब्दस्य रूपाणि सन्ति। शत्रुप्रत्ययान्त स्त्रीलिङ्गशब्दस्य रूपाणि अत्र सन्ति। तर्हि तत्र गच्छन्ति, पठन्ति, लिखन्ति, खादन्ति एवं स्त्रीलिङ्गरूपाणि भवन्ति। किन्तु केचन धातवः भिन्नाः सन्ति, तेषां रूपाणि भिन्नानि सन्ति। अतः तत्र कुर्वती, जानति, शृण्वति इति, रुदति, ददति एवं रूपाणि भवन्ति। अधुना केषां धातूनां रूपाणि शत्रुप्रत्ययान्त स्त्रीलिङ्गरूपाणि गच्छन्ति, पठन्ति, लिखन्ति एवं न युक्तानि भवन्ति, तथा केषां धातूनां रूपाणि न इति अक्षरेण विना सन्ति। कुर्वती, जानति, ददति, रुदति अत्र न मध्ये नास्ति। तर्हि एते के धातवः इत्यस्य नियमः अत्र अस्ति पञ्चमपाठे। पश्यन्तु, वयं किं पश्यामः? लट् लकारस्य प्रथमपुरुषस्य बहुवचनं पश्यामः। तत्र कानि रूपाणि सन्ति? लिखन्ति, गच्छन्ति इति प्रथमपुरुषस्य बहुवचनम्। एतेषां धातूनां यानि रूपाणि सन्ति ततः वयं ति निष्कासयामः। लिखन्, चलन्, हसन्, खेलन्, गच्छन् इति रूपाणि पुल्लिङ्गे भवन्ति, शत्रुप्रत्ययान्तरूपाणि। तत्र एव वयं स्मरामः, तितः पूर्वं तत्र ह्रस्व अकारः अस्ति वा? गच्छन्ति, अत्र तितः पूर्वम् अकारः अस्ति। पठन्ति, तितः पूर्वं पठन्ति ठ अकारः अस्ति। लिखन्ति, तितः पूर्वम् अकारः अस्ति, लिखन्ति ख इति अकारः अस्ति। अतः एतेषां यदा शत्रुप्रत्ययान्त स्त्रीलिङ्गरूपाणि भवन्ति तदा मध्ये न आगच्छति। अतः गच्छति इत्यस्य शत्रुप्रत्ययान्तं स्त्रीलिङ्गरूपं गच्छन्ति। लिखति इत्यस्य स्त्रीलिङ्गरूपं लिखन्ति। किन्तु येषां धातूनां तितः पूर्वम् अकारः नास्ति, तत्र शत्रुप्रत्ययान्त स्त्रीलिङ्गरूपे न आगच्छति, तत्र नकारः नास्ति। यथा करोति, अत्र तितः पूर्वम् ओ अस्ति, करोति रो ओ अस्ति। अतः शत्रुप्रत्ययान्त स्त्रीलिङ्गरूपे नकारः नास्ति, कुर्वति इति रूपं भवति। पुनः पश्यन्तु, ददाति, प्रथमपुरुषे एकवचने तितः पूर्वम् आ अस्ति, ददाति, दा आ अस्ति। अतः शत्रुप्रत्ययान्त स्त्रीलिङ्गरूपे नकारः नास्ति, ददति इति रूपं भवति। रोदिति, प्रथमपुरुषस्य एकवचने तितः पूर्वं रोदिति इ अस्ति, रोदिति दि इ अस्ति। अतः शत्रुप्रत्ययान्त स्त्रीलिङ्गरूपे नकारः नास्ति, रुदति एवं रूपं भवति इति अत्र पञ्चमपाठे शत्रुप्रत्ययान्त स्त्रीलिङ्गकृदन्तानां
कः नियमः इति पाठितम् अस्ति। अधुना एतेषां रूपाणि कथं भवति? प्रथमा विभक्तिः लेखिका कुर्वती, लेखिके कुर्वत्यौ, लेखिकाः कुर्वत्यः। एवं स्त्रीलिङ्गे प्रथमा विभक्तिः एकवचनं द्विवचनं बहुवचनं च भवति इति अस्मिन् पाठे दर्शितम् अस्ति। इदानीं षष्ठः पाठः। षष्ठे पाठे किं दर्शितमस्ति? स्त्रीलिङ्गरूपाणाम् उपयोगः। स्त्रीलिङ्गरूपाणां तालिका निर्माणं कर्तुं शक्नुमः। तेन तत्र दर्शिता अपि अस्ति, तस्मिन् पाठे लिखिता अस्ति। पुनः एतेषां रूपाणाम् उपयोगं कृत्वा वाक्यानि अपि तत्र सन्ति। वयमपि वाक्यरचनां कुर्मः। अत्र कथं सन्ति रूपाणि? पठन्ती लेखिका, पठन्त्यौ लेखिके, पठन्त्यः लेखिकाः, पठन्तीं लेखिकां, पठन्त्यौ लेखिके, पठन्तीः लेखिकाः द्वितीया, पठन्त्या लेखिकया, पठन्तीभ्यां लेखिकाभ्यां, पठन्तीभिः लेखिकाभिः तृतीया, पठन्त्यै लेखिकायै, पठन्तीभ्यां लेखिकाभ्यां, पठन्तीभ्यः लेखिकाभ्यः चतुर्थी, पठन्त्याः लेखिकायाः, पठन्तीभ्यां लेखिकाभ्यां, पठन्तीभ्यः लेखिकाभ्यः पंचमी, पठन्त्याः लेखिकायाः, पठन्त्योः लेखिकयोः, पठन्तीनां लेखिकानां षष्ठी, पठन्त्यां लेखिकायां, पठन्त्योः लेखिकयोः, पठन्तीषु लेखिकासु सप्तमी। हे पठन्ती लेखिके, हे पठन्त्यौ लेखिके, हे पठन्त्यः लेखिकाः सम्बोधनम्। एवं वयं रूपाणि पश्यामः, अनन्तरं वाक्यरचनां कुर्मः। इदानीं पठन्ती लेखिका लेखं लिखति। पठन्तीं लेखिकाम् अहं प्रश्नं पृच्छामि। पठन्त्या लेखिकया कविता लिखिता। पठन्त्यै लेखिकायै अहं लेखनीं ददामि। पठन्त्याः लेखिकायाः कवितासङ्ग्रहम् अहं स्वीकरोमि। पठन्त्याः लेखिकायाः काव्यसङ्ग्रहः उत्तमः अस्ति। पठन्त्यां लेखिकायां मम प्रीतिः अस्ति। हे पठन्ती लेखिके, भवती भोजनं खादतु। एवं वाक्यानि कर्तुं शक्नुमः। पुनः सप्तमः पाठः। इदानीम् अत्र शानच् प्रत्ययान्तानां परिचयः अस्ति। शानच् प्रत्ययाः केषां कृते? आत्मनेपदीनां धातूनां कृते। वर्तमानकालं दर्शयितुं कर्तरिप्रयोगे धातुतः निर्मितम् एतत् कृदन्तं विशेषणम् अस्ति। यथा परस्मैपदीनां धातूनां कृते शत्रुप्रत्ययः, आत्मनेपदीनां धातूनां कृते शानच् प्रत्ययः। शानच् इति प्रत्ययस्य व्याकरणी संज्ञा अस्ति, किन्तु प्रत्यक्षतया मान अथवा आन इति अक्षरं योजितं प्रत्ययरूपेण योजितं भवति। मान अथवा आन इति प्रत्ययः तत्र योजितः भवति। तर्हि अधुना प्रश्नः अस्ति, मान प्रत्ययः केषां कृते? आन प्रत्ययः केषां कृते? मान प्रत्ययः कदा योजितः भवति? यदा धातुः अस्ति तस्य कः गणः इति द्रष्टव्यम्। प्रथमगणः, चतुर्थगणः, षष्ठगणः तथा दशमगणः अस्ति, तर्हि मान प्रत्ययः योजितः भवति। द्वितीयगणः, तृतीयगणः, पञ्चमगणः, सप्तमगणः, अष्टमगणः, नवमगणः वा अस्ति, तर्हि आन् इति प्रत्ययः योजितः भवति। एवं रूपं कथं भवति? छात्रः भाषमाणः, बोलनारा मुलगा, छात्रः ब्रुवाणः। अधुना अत्र अर्थः समानः अस्ति। भेदः कः? भाष इति धातुः प्रथमगणीयः, अतः तत्र मान प्रत्ययस्य योजना भाषमाणः। पुनः
ब्रू इति धातुः द्वितीयगणीयः, अतः तत्र आन् इति प्रत्ययः योजितः। ब्रुवाणः इति पुल्लिङ्गे। स्त्रीलिङ्गे बालिका भाषमाणा, बालिका ब्रुवाणम्। नपुंसकलिङ्गे मित्रं भाषमाणं, मित्रं ब्रुवाणम्। अधुना आन् अथवा मान् इति अकारान्त प्रत्ययः पुल्लिङ्गे यथा देवशब्दः अकारान्तः, नपुंसकलिङ्गे यथा मित्रशब्दः अकारान्तः, तथा एतेषां रूपाणि भवन्ति। स्त्रीलिङ्गे एषः प्रत्ययः आकारान्तः भवति, अतः यथा सीता, बालिका, महिला, वनिता आकारान्तशब्दाः, माला एते शब्दाः सन्ति, तथा रूपाणि भवन्ति। अतः एतेषां रूपाणां प्रयोगः सुलभः भवति। एवं प्रथमा विभक्तिः बालकः भाषमाणः, बालकौ भाषमाणौ, बालकाः भाषमाणाः प्रथमा, बालिका भाषमाणा, बालिके भाषमाणी, बालिकाः भाषमाणाः द्वितीया। क्षम्यताम्, प्रथमा स्त्रीलिङ्गे प्रथमा, मित्रं भाषमाणं, मित्रे भाषमाणे, मित्राणि भाषमाणानि इति नपुंसकलिङ्गे प्रथमा। तर्हि पुल्लिङ्ग स्त्रीलिङ्ग नपुंसकलिङ्ग शब्दानां प्रथमा विभक्तिः अत्र दर्शिता अस्ति। पुनः अत्रापि आन् प्रत्ययानां योजना कदा भवति? यदा द्वितीय, तृतीय, पंचम, सप्तम, अष्टम, नवम गणीयः धातुः अस्ति, आत्मनेपदी धातुः अस्ति, तदा आन् इति प्रत्ययस्य योजना भवति। छात्रः कुर्वाणः, बालिका ददाना, सखी क्रीणाना, मित्रं विक्रीणानम्, एवं रूपाणि भवन्ति। तत्रापि प्रथमा विभक्तिः कथं भवति इति वयं द्रष्टुं शक्नुमः। एवं सप्तमपाठे क्षम्यताम्, शानच् प्रत्ययानां योजना कथं भवति इति दर्शितम्